साधनपादः साधनपादः तपस्वाध्याय ईश्वरप्रणिधानानि क्रियायोगः समाधिभावनार्थः क्लेशतनुकरणार्थश्च अविद्या अस्मिता राग द्वेष अभिनिवेशाः क्लेशाः अविद्या क्षेत्रमुत्तरेषां प्रसुप्त तनु विच्छिन्न उदाराणाम् अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुख आत्मख्यातिर् अविद्या दृग्दर्शनशक्त्योर् एकात्मदेव अस्मिता सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तथारूढो अभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानहेयाः तद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टादृष्ट जन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः ते ह्लाद परितापफलाः पुण्यापुण्य हेतुत्वात् परिणाम ताप संस्कार दुःखैर् गुणवृत्तिविरोधाश्च दुःखमेव सर्वं विवेकिनः हेयं दुःखं अनागतं द्रष्टृदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रिया स्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यं विशेषाविशेष लिंगमात्रालिंगानि
लिङ्गमात्रालिङ्गानि गुणपर्वाणि गुणपर्वाणि द्रष्टा द्रष्टा दृशिमात्रः दृशिमात्रः शुद्धोऽपि शुद्धोऽपि प्रत्ययानुपश्यः प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा दृश्यस्यात्मा कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्त्योः स्वरूपोपलब्धि हेतुः संयोगः तस्य हेतुरविद्या तदभावात् संयोगाभावो हानं तदृशेः कैवल्यं विवेकख्यातिर् अविप्लवा हानोपायः तस्य सप्तधा प्रान्तभूमिः प्रज्ञा योगाङ्गानुष्ठानात् अशुद्धिक्षये ज्ञानदीप्तिर् आविवेकख्याते यमनियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयो अष्टावङ्गानि तत्राहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रहाः यमाः जातिदेशकाल समयानवच्छिन्नाः सार्वभौमा महाव्रतं शौच सन्तोष तपः स्वाध्याय ईश्वर प्रणिधानानि नियमाः वितर्कबाधने प्रतिपक्षभावनम् वितर्काहिंसादयः कृतकारित अनुमोदिताः लोभ क्रोध मोहपूर्वकाः मृदुमध्य अधिमात्राः दुःखाज्ञान अनन्तफलाः इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ
तत्सन्निधौ वैरत्यागः वैरत्यागः सत्यप्रतिष्ठायां सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायाम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम् सर्वरत्नोपस्थानं ब्रह्मचर्यप्रतिष्ठायाम् ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः वीर्यलाभः